ఓం శ్రీ మహాగణాధిపతి నమ శ్రీ గురుభ్యో నమ శ్రీ మాత్రే నమ శ్రీ శివశంకర స్తోత్రం ఓం నమ శివాయ శ్రీ పార్వతీదేవితో కూడి నిత్యం పరమేశ్వరుడు మనల్ని రక్షిస్తూ ఉంటాడు ఈయన చరణాలను శివశంకర స్తోత్రం లాంటి స్తోత్రాలను పఠిస్తూ లేదా వింటూ స్మరిస్తూ ఉండాలి తద్వారా మనకు భయనాశనం కలుగుతుంది ఫలిదోష నివారణ జరుగుతుంది ఆ స్వామి మన కోరికలన్నీ తీర్చి చివరకు శివ సాయుధ్యాన్ని ప్రసాదిస్తాడని పెద్దలు చెప్తారు శుభమస్తు మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసి పెట్టాను వాటిని విని భగవంతుని కృపకు కండి వివిధ రకాల ప్రయోజనాలను పొందండి థ్యాంక్ యూ శ్రీ శివశంకర స్తోత్రం పటలి कृतताडनपरिपीडनमरणागमसमये उमया सह मम चेतसि यमशासननिवसन् शिवशङ्कर शिवशङ्कर हर मे हर दुरितम् असदिन्द्रियविषयोदयसुखसात्कृतसुकृते परदूषणपरिमोक्षणकृतपातकविकृते शमनानन भवकानननिरतेर्भवशरणम् शिवशङ्कर शिवशङ्कर हर मे हर दुरितं विषयाभिधबिशायुधपिशितायित सुखतो मकरायित कृतसाहस विपदम् परमालय परिपालय परितापितमनिषं शिवशङ्कर शिवशङ्कर हर मे हर दुरितं दयिता मम दुहिता मम जननी मम जनको मम कल्पितमतिसन्तति मरुभूमिषु निरतं गिरिजासुखजनितासुखवसतिं कुरु सुखिनं शिवशङ्कर शिवशङ्कर हर मे हर दुरितं जनिनाशनमृतिमोचनशिवपूजननिरते अभितोदृशमिदमीदृशमहमावह इतिहा गजगच्छप जनदिश्रमविमलीकुरु सुमतिम् शिवशङ्कर शिवशङ्कर हर मे हर दुरितं त्वयि तिष्ठति हृदये वसुमार्गण कृपणे क्षणमनसा शिवविमुखम् अकृताह्निकमसुपोषकमवतार्गिरिसुतया शिवशङ्कर शिवशङ्कर हर मे हर दुरितं पितराविति सुखदाविति शिशुना कृतहृदयौ शिवया हृतपयके हृदि जनितं तव सुकृतम् इति मे शिवहृदयं भवतात्तव दयया शिवशंकर शिवशङ्कर हर मे हर दुरितं शरणागतभरणाश्रितकरुणामृतजलधे शरणं तव चरणौ शिव मम वसते। परिचिन्मय जगदामय भिषजेन तिरवतात् शिवशङ्कर शिवशङ्कर हर मे हर दुरितं विविदादिभिरतिभीतिभिरकृतादिकसुकृतं शतकोटिषु नरकादिषु हतपातकविवशिं दृढमामव सुकृति भव शिवया सह कृपया शिवशङ्कर शिवशङ्कर हर मे हर दुरितं कलिनाशनगरलाशनकमलासन विनुता करुणाकर कमलापतिनयनार्चितकरुणाकृतिचरणा करुणाकरमुनिसेवित कर भवसागरहरणा शिवशङ्कर शिवशङ्कर हर मे हर दुरितं विजितेन्द्रियविभुधार्चितविमलाम्बुजचरणा भवनाशन भयनाशन हृदय मुनिवेषण हणिभूषणमुनिवेषण मदनान्तकशरणम् शिवशङ्कर शिवशङ्कर हर मे हर दुरितं त्रिपुरान्त्रकत्रिदशेश्वर त्रिगुणात्मकशम्भो वृषवाहनविषदूषणपतितोद्धरशरणं कनकासन कनकाम्बरकलिनाशनशरणं शिवशङ्कर शिवशङ्कर हर मे हर दुरितम् इति श्रीशिवशङ्करस्तोत्रं सर्वं शिष्यवार्पणमस्ति